कुर्वात पुरेश पंचरत्न रचने जनानां hmm, कल्याणूपाय कलौ जना कल्याणदाबे कंबादिदिव्यायुधसत्कराय ധീശനമോ നമസ്തേ നാരായണ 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 नारायणेत्यादिजपद्भिरुचैः भक्तै सदा पूर्णमहालयाया स्वतीर्थगाङ्गोपमवारिमग्ना निवर्तिताशेषरुजे नमस्ते नारायण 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 नारायण

स्वतैरसंसेवकरोगहर्त्रे स्वातालयाधीश नमो नमस्ते नारायण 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 नारायणं नारायण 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 बालाकीया तव सन्निधाने दिव्यानदानात् परिपालयद्भिः सदा पठद्भिश्च पुराणरत्नम् ஸ்ஸ்து நமோ நாராயண நாராய நாராயண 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 நாராயணம் நாராயண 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 नित्यानदात्रे च महीसुरेभ्यः नित्यं पूजिताय मात्रा च पित्रा च ततोद्धवेन सम्पूजितायास्तु नमो नमस्ते नारायण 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 अनन्तरात्यमहीप्रणीतं स्तोत्रं पटेद्यस्तु नरस्त्रिकालम् वातालयेशस्य कृपाबलेन लभेत सर्वाणि च मङ्गलानि नारायण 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 गुरुवातपुरीश पञ्चकाख्यम् स्तुतिरत्नं पठता सुमङ्गलं स्यात् कृति चापि विशेषहरि स्वयन्तु തുല്യദേഹകാതി നാരായണ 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 നാരണ は。